नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् करोम्यहं पाणिनीयप्रवेशाय पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदी। लघुसिद्धान्तकौमुदीम्। अस्माभिः हल्सन्धिप्रकरणे आगमविषयकाः केचन नियमाः दृश्यन्ते। तेषु नियमेषु मुख्यत्वेन यदि आगमाः टित् आगमाः भवन्ति चेत् ते कुत्र करणीयाः तद्विषयकम् अस्माभिः पठितं। मित् अस्ति अथवा कित् अस्ति, सः कित् आगमः मित् आगमः कुत्र कर्तव्यः तद्विषये अपि अस्माभिः पठितं। ततः कुक्टुक् इति कित् आगमः आसीत्, सः अन्ते कृतः यस्य कृते विहितः। ततः धुट् इति कश्चन आगमविशेषः अस्माभिः पठितः। ततः एकः तुक् इति अपि आगमः अस्माभिः पठितः। अधुना अग्रिमः अस्ति गमुट् इति टित् आगमः। तस्मिन् विषये अधुना पठिष्यामः। स्लैड् शेर् करोमि। दृश्यते खलु? आम् आम्। गमुट् आगमः इति तस्य नाम। सूत्रमस्ति गमोरस्वादचिगमुं नित्यम्। सूत्रमस्ति। सूत्रार्थः कृतः वर्तते रस्वात् परः यः गं तदन्तं यत्पदं तस्मात् परस्य अचः गमुट् इति आगमः स्यात्। अधुना सर्वप्रथमतया यदि माहेश्वरसूत्राणि स्मर्यन्ते चेत् भवद्भिः ज्ञायते गम् इत्यस्य कः अर्थः? यमाङ्गणम्। हाँ, यमङ्गणनं। यमङ्गणनं तत्र गम् इति प्रत्याहारे ङ् इति आरभ्य मकारपर्यन्तं पठनीयं चेत् ञ इति त्यक्तव्यः, च वर्गस्य यकार त्यक्तव्यः। म यमं मकारः अपि पगणस्थः त्यक्तव्यः। पश्यन्तु कियत् चिन्तनं कृतं स्यात् तैः। गम् इति सूत्रं करणीयम् आसीत् इति कृत्वा तत्र यः क्रमः वर्तते प्रथमतया तैः यमङ्गणनं चकारवर्गस्थ तालुवर्णः प्रथमतया सः प्रथमतया तत्र स्थापितः। ततः वर्गस्य अनुनासिके ततः यम मकारः पवर्गस्थ स अपि तैः स्थापितः आसीत्। तयोः उभयोः परित्यागः तैः कृतं। ततः ङ् न न इति त्रिविधः वर्णः तत्र स्थापितः। कस्मात्? तस्य द्वित्वं भवति। द्वित्वं भवति इत्युक्ते तत्र पुनः आगमः भवति। कथम्? अधुना पश्यन्तु, सूत्रार्थं पश्यन्तु। गमः ह्रस्वात्, अत्र ङ्गम् इत्यस्य अर्थः ङ्ग न मूर्धन्यनकार एण्ड् दन्त्यनकार। ङ्ग मूर्धन्यनकार दन्त्यनकार ह्रस्वात् अचि परे सति गमुट् नित्यं भवति। यदि गम भवति, गम इत्यस्य प्राक् किं भवेत्? ह्रस्व भवेत्। ततः अनन्तरं गम इत्यस्य अनन्तरम् अच् भवेत्। ततः गमुट् आगमः भवति, नित्यं भवति। अधुना सूत्रार्थं प्रति गच्छामः। ह्रस्वात् इति अस्य विशेषणं वर्तते। कीदृशः गम् उच्यते? यस्य प्राक् ह्रस्ववर्णः वर्तते, अथवा ह्रस्वात् परः यहङ्गम्। उभयता ज्ञातुं शक्यते। कथं? ह्रस्वाद्गमः नाम किं? यस्य प्राक् ह्रस्ववर्णः वर्तते, यस्मात् प्राक् ह्रस्ववर्णः वर्तते
ततः यदि गम प्रत्याहार गम प्रत्याहारात् अनन्तरं यदि अच् स्वरः विद्यते चेत् गम इत्यस्य गमुट् आगमः भवति। अधुना गमुट् नाम किम्? ङकारस्य स्थाने ङुट् आगमः, नुक नकारस्य स्थाने नुट् आगमः तथा नकारस्य स्थाने नुट् आगमः इति क्रमेण भवति। यथास्थानं स्थान्यन्तरतमः नाम यथासङ्ख्यमनुदेश्य समानं तत् सूत्रं वस्तुतः अत्र उपयोक्तुं वयं शक्नुमः। अस्तु, अधुना अवगच्छन्तु, अत्र किञ्चित् रस्वात् इति पदं तैः दत्तं, किन्तु कस्मात् रस्वात् किं स्यात्? ङ स्यात्, न स्यात् तथा न स्यात्। तादृकः रस्व नकार ङकार नकार नकार विद्यते, तस्य किं भवति? तस्य आगमः भवति। किन्तु कदा? यदि निमित्तं मध्ये अच् वर्तते, कोऽपि स्वरः अग्रे भवेत्, कोऽपि नाम किं? रस्व भवेत् उत दीर्घ भवेत्, अग्रे समस्या नास्ति, किन्तु पृष्ठतः किं भवेत्? रस्व एव भवेत्, रस्ववर्णः भवेत् इति अर्थः। अवगतम्? अधुना उदाहरणं प्रति गच्छामः। प्रत्यङ् प्लस् आत्मा इति उदाहरणम्। आत्मा। तत्र पदस्य अन्ते ङ इति वर्णः वर्तते। ङ इत्यस्मात् प्राक् तत्र रस्व अकारः वर्तते, अ इति वर्णः इति स्वरः वर्तते, रस्वः अस्ति। ङ इत्यस्य अनन्तरं स्वरः विद्यते, आ इति अपि स्वरः अस्ति, अच् मध्ये आगच्छति। यदि तादृक् स्थितिः वर्तते चेत् ङ इत्यस्य कृते कः आगमः विहितः? गमुट् आगमः विहितः। गमुट् इत्यत्रापि ङुट् नुट् तथा नुट् इति आगमत्रयाः, आगमत्रयं चेत् ततः कः कर्तव्यः इति प्रश्नश्चेत् तत्र ङकारस्य स्थाने यथाक्रमं ङुट् इति आगमः। अधुना अयम् आगमः कीदृशः वर्तते? तस्य टकारस्य इत् संज्ञा अस्ति इति कृत्वा सः केन नाम्ना ज्ञायते? कित् अस्ति, मित् अस्ति उत टित् अस्ति? तत् स्मर्तव्यं। टकारस्य इत् अस्ति इति कृत्वा सः टित्। अधुना टित् आगमः यस्य कृते विहितः सः कुत्र कर्तव्यः भवति? यदि टित् अस्ति चेत् आद्यन्तौ टकितौ, यस्य कृते विहितः तस्य आदौ भवति इति अर्थः। अधुना अत्र स्थापितः प्रत्यङ् प्लस् ङ इति आनीतः प्लस् आत्मा इति तत्र स्थापितः। हाँ, अधुना यदि अत्र यद्यपि सूत्रे सप्तमी विभक्ति पदम आसीत्, किन्तु सूत्रार्थकरणवेलायां तैः उक्तं तस्मात् तदन्तं यत् पदं तस्मात् परः विद्यमानः यः अच् तस्य अचः गमुट् स्यात् इति उक्तं। तस्य अचः गमुट् स्यात्। अधुना अत्र सप्तमीस्थं यत् पदं तत् षष्ठ्यन्तमध्ये विपरिणमति। मया पूर्वमेव उक्तम् आसीत्, यदि सूत्रे पञ्चमी विभक्तिस्थं किमपि पदं वर्तते चेत् अग्रिमः सप्तम्यन्तं पदं षष्ठ्यन्तमध्ये विपरिणमति इति कृत्वा तैः अधुना अत्र परस्य अचः इति षष्ठ्यन्तं पदं स्वीकृतम्। अधुना षष्ठ्यन्तं पदं यद् वर्तते तत् किं भवति? स्थानी भवति। हाँ, नाम अत्र अचः अस्मिन् उदाहरणे अचः कुत्र वर्तते? अचि इति कथनेन अचि इति सप्तम्यन्तम् अच् अत्र उदाहरणे कुत्र अस्ति? प्रत्यङ् प्लस् आत्मा इत्यत्र आत्मा इत्यत्र आकारः वर्तते।
अधुना तस्य अर्थकरणवेलायां षष्ठ्यन्तरूपम् अभूत् नाम किम् अयं स्थानिः अस्ति यस् अस्य कृते आगमः विहितः अस्य कृते विहितः अस्ति इति कृत्वा अस्य आदौ सः ङुट् आगमः भविष्यति इति अर्थः। आत्मा इति शब्दस्य कृते विहितः नाम आकार इति स्वरः तस्य स्वरस्य कृते विहितः अस्ति इति कृत्वा तस्य आदौ सः आदेशः भवति इति अर्थः। तत्र किं करोमि स्पष्टतायै अहमत्र समीपे लिखामि। कस्य कृते विहितः अस्य अकारस्य कृते इत्यादिकं ज्ञातव्यम्। अस्तु एतद् उदाहरणं स्पष्टं। तत्र किं भविष्यति अधुना प्रत्यङ्गात्मा इति रूपं भविष्यति प्रथमम् उदाहरणम्। अन्तरात्मा इति तस्य अर्थः जीवात्मा इत्यादिकम्। अस्तु सुगन् प्लस् ईशः अत्रापि तथैव अवगन्तव्यम्। गम् इत्यत्र ङ न तथा न नकारः वर्तते अत्रापि नकारः वर्तते। नकारात् पूर्वं किं स्यात् ह्रस्व अकारः स्यात् ह्रस्वस्वरः स्यात् क्षम्यतां कोऽपि ह्रस्वस्वरः तत्र भवितुम् अर्हति। ह्रस्वस्वरः यदि अस्ति नकारात् अनन्तरं यदि अच् वर्तते नाम कोऽपि स्वरः वर्तते ह्रस्वो भवेत् उत दीर्घो भवेत् तत्र समस्या नास्ति। अत्र नकारस्य किं भवति नुट् इति आगमः भविष्यति यदि तादृक्स्थितिः वर्तते चेत्। अधुना अत्र किं सुगण् इति आसीत् तस्मात् प्राक् ह्रस्वस्वरः आसीत् तथा नकारात् परं दीर्घस्वरः अथवा कोऽपि स्वरः प्रचलति तेन किं नुट् इति आगमः सः कुत्र कर्तव्यः तद् ज्ञातव्यं। टित् अस्ति अयमपि इति कृत्वा यस्य कृते विहितः तस्य आदौ भवति इति अर्थः। तेन सुगण्णीशः इति रूपं सञ्जातं। पुनः एकवारम् अवगच्छन्तु तत्र किं किम् आवश्यकं। प्रथम ह्रस्वस्वर आवश्यकः। ह्रस्वात् स्वरात् either there should be ङ or nakara or nakara. After that ङ na तथा nakara tatra should be there should be vowels, any vowel. Okay, rasva vowel, in between there should be either ङ मूर्धन्य nakara अथवा nakara. Thereafter there should be vowel. Then what will happen that ङकार णकार or nakara will get dvitvam. Okay, that's it. Another example. सुगण्णीशः done. सन plus अच्युतः. सन plus अच्युतः. अत्र पुनः तथैव स इत्यत्र विद्यमानः ह्रस्व अकारः अस्ति। न इति वर्णः तत्र अस्ति। नकारात् परं किम् आवश्यकं कोऽपि स्वरः आवश्यकः। अत्र अकारः अस्ति। तस्य नकारस्य किं भवति नुट् आगमः भवति नाम चेत् अधुना नुट् आगमः पुनः तत्र तस्य टकारस्य संज्ञा अस्ति इति कृत्वा सः कुत्र कर्तव्यः यस्य कृते विहितः तस्य आदौ कर्तव्यः। आदौ कृतः चेत् तेन रूपं भवति सन्नच्युतः। अस्य गमुट् आगमस्य बहूनि उदाहरणानि शास्त्रग्रन्थेषु लभ्यन्ते। अस्माभिः यदा वोवल् सन्धि प्रकरणम् अधीतम् आङ्ग्लभाषायां कोर्स् कृतः आसीत् बेसिक् संस्कृत तत्र बहूनि उदाहरणानि मया प्रतिपादितानि आसन् भवन्तः स्मरेयुः। अस्तु अत्र प्रत्यङ्गात्मा सुगण्णीशः सन्नच्युत इति वरदराजाचार्यैः इमानि एव उदाहरणानि प्रदत्तानि इति कृत्वा तानि पर्याप्तानि अत्र सूत्रार्थम् अवगन्तुम्। अधुना अग्रे सरामः। स्पष्टमस्ति चेत् अग्रे सरामः। अधुना अत्र विशिष्टम् आगमप्रकरणं यदासीत् तस्य मुख्यभागः पुनः समाप्तः। अधुना ऋत्वविषयक केचन नियमाः भवन्ति तान् नियमान् वयम् अधीमहे अधुना।
अयं लघुसिद्धान्तकौमुदौ अयं प्रकारः नास्ति, इदं सूत्रं नास्ति, किन्तु मुख्यम् अस्ति इति कृत्वा मया अत्र आनीतं, प्रसङ्गः अस्ति इति कृत्वा मया आनीतम् अत्र। तत् पठामः एकवारं, भवतामपि उपयोगाय भविष्यति इति कृत्वा। सम्परिभ्यां करोतौ भूषणे, यदि करोति इति क्रियापदं भवति, टु डू, तस्मात् प्राक् यदि सम अथवा परि इति उपसर्गः भवति, सम प्लस करोति अथवा परि प्लस करोति इति समपूर्वक करोति इति क्रियापदं भवति, अथवा परि प्लस करोति क्रियापदं वर्तते चेत् तत्र सुट् आगमः भवति इति अर्थः। सुट् आगमः भवति इति अर्थः। पुनः एकवारं वदामि, अत्र किं करणीयं, वस्तुतः ऋत्वम् इति न वक्तव्यम्, अत्र तु सुट् आगमः वर्तते। निमेषमेकं, लेखनसमस्या वर्तते। अस्तु, अर्थः ज्ञातव्यः। सम परि इति एताभ्यां भूषणार्थे करोतु करोति इति धातु अग्रे वर्तते चेत् तस्य कात् पूर्वः किं भवति, सुट् आगमः भवति। ककारात् प्राक् सुट् आगमः भवति इति अर्थः। पश्यन्तु, सम उपसर्गः स्यात्, तस्मात् अनन्तरं करोति इति धातु स्यात्, किन्तु सः करोति धातु यदि भूषण अर्थे उपयुज्यते चेत् तत्र करोति इति धातोः प्राक् सुट् आगमः कर्तव्यः इति। वस्तुतः परतः कात् पूर्वः इति तु वक्तुं तत्र वस्तुतः आवश्यकता नास्ति, किन्तु स्पष्टतायै तैः उच्यते। यतोहि यस्य कृते विहितः वर्तते तस्य एव सुट् आगमः नाम आदौ भविष्यति आद्यन्तौ टकितौ इत्यनेन, किन्तु तैः अधिकस्पष्टतायै उच्यते कात् पूर्वः, पूर्वः नाम आदौ चेत् तेन अत्र सुट् आगमः भवति। सुट् आगमः नाम किं, सकार एव अवशिष्यते, उकारस्य तु उच्चारणार्थ स्थापितः, तस्य उपदेशे अच अनुनासिक इति इत्यनेन लोपः भवति। टकारस्य अपि इत् संज्ञा वर्तते, तस्य इत् संज्ञा किमर्थं, यतोहि आदौ आदेशः करणीयः आसीत् इति कृत्वा टित् संज्ञा, टित् संज्ञायाः अपरं फलं भवति तस्य लोपः इति कृत्वा लोपः भवति, अवशिष्यते सकार एव। तेन किं रूपं, संस्करोति इति रूपं भवति, संस्करोति। तथैव संस्कृतं वस्तुतः सम्यक् क्रियते अथवा सम्यक् कृतं, यत् सम्यक् कृतं भवति तस्य नाम संस्कृतं, किन्तु तत्र कृतम् इति रूपम् अस्ति, सम् इति उपसर्गः, मध्ये एव अयं सकारः कुतः आनीतः इति प्रश्नः सर्वदा एव मनसि उद्भवति। यदि केचन अधुना पृच्छन्ति, यदि भवन्तः संस्कृतं ये पाठयन्ति तान् यदि पृच्छन्ति, तत्र सम् इति उपसर्गः अस्तु, किन्तु कृतम् इति क्तप्रत्ययान्तरूपं, मध्ये एव सकारः कुतः आगतः इति प्रश्नः कर्तुं शक्यते, किन्तु तेषां परीक्षायै न, केवल यदि ते न जानन्ति तेषां बोधनाय भवन्तः प्रष्टुम् अर्हन्ति। तथैव सम प्लस कृतिः, वस्तुतः कृतिः इति कृदन्तरूपं चेत् तत्र सकारः कुतः आगतः इति प्रश्नश्चेत् पुनः सम्परिभ्यां करोतौ भूषणे इति सूत्रेण तत्र संस्करोति, संस्कृतं, संस्कृतिः इत्यादयः शब्दाः भवन्ति। तथैव परि इति उपसर्गः वर्तते, प्लस करोति इति तत्र धातु, तत्रापि परि उपसर्गपूर्वक करोति धातु विद्यते चेत् करोति धातोः सुट् आगमः भवति। सुट् आगमः आदौ भवति टित्वात् इति कृत्वा तत्र सकारः आगतः। सकारस्य तत्र मूर्धन्यषकारे परिवर्तनं भवति। कथं भवति, सूत्र अधुना आगमिष्यति तिङन्त सुबन्तप्रकरणे।
आदेशप्रत्यययोः तेन सूत्रेण अत्र मूर्धन्यषकारः भवति चेत् परिष्करोति परिष्कारः इति रूपद्वयम् अथवा तत्र बहवः कृदन्तः प्रत्ययाः कर्तुं शक्यन्ते परिष्कृतिः इत्यादिकं सर्वं परिष्कृतम् इत्यादिकं सर्वम् अस्तु अत्र संस्कारः इति अपि रूपं स्थापितुं शक्यते तादृक् बहूनि रूपाणि स्थापितुं शक्यन्ते अस्तु अत्र वस्तुतः अग्रिमं यत् सूत्रं वर्तते तस्य कृते इदं सूत्रम् आवश्यकमस्ति इति कृत्वा मया विहितम् अस्तु अधुना अग्रिमं सूत्रमस्ति समः सुटे इति सूत्रम् अनेन सूत्रेण किम् उच्यते अधुना यदि सुटि नाम सुट् प्रत्ययः परे वर्तते कस्मात् परे यदि तत्र सम् उपसर्गपूर्वक किमपि रूपम् अस्ति सम् उपसर्ग अनन्तरं यदि सकारागमः कृतः वर्तते चेत् तत्र मध्ये एव रुः भवति इति अर्थः पश्यन्तु किं किम् आवश्यकं सम् इति उपसर्गः आवश्यकः सम् उपसर्गानन्तरं तत्र किम् आवश्यकं सुट् आगमः आवश्यकः तेन किं भवति सम् इत्यस्य कृते रुः इति भवति नाम रकारादेशः भवति ऋत्वं भवति रु नाम किं तत्रापि र एव अवशिष्यते उकारः तु उच्चारणार्थ एव अस्तु उदाहरणं किं तत् पश्यामः सुटि इत्यस्य कः अर्थः सुट् आगमे परे सति सुटि नाम किं यदि अग्रे सुट् इति आगमः परे विद्यते चेत् समः इत्यस्य कः अर्थः सम् इति कश्चन उपसर्ग तस्य सम् इति षष्ठ्यन्तरूपं भवति समः सम् समौ समः जगज्जगतौ भूभुरुतौ भूभुरुतः तावत् पुल्लिङ्गे यदि चालयामः चेत् सम् समौ समः इति कृत्वा अन्ते षष्ठ्यन्तरूपं भवति समः प्रथमा एकवचनं समः इति षष्ठी एकवचनं समः इति रूपं भवति सम् उपसर्गस्य इति अर्थः कर्तुं शक्यते सम् इति उपसर्गस्य किं भवति रुः भवति रु इत्यस्य कः अर्थः वस्तुतः र इति भवति तर्हि तत्र अनुनासिक इत्यादिकं किमर्थं सः अनुनासिकः उकारः उच्चारणार्थः वर्तते तस्य इत् संज्ञा अपि अस्ति इति कृत्वा केवल किम् अवशिष्यते रकार एव अवशिष्यते अस्तु तेन तस्य एव रेफादेशः अथवा ऋत्वम् इति तस्य व्यवहारः भवति ऋत्वं भवति नाम किं र आदेशरूपेण भवति इति अर्थः अस्तु उदाहरणं किं नूतनम् उदाहरणम् अस्ति तत्र सम् इति उपसर्गः अग्रे कर्ता इति रूपम् आसीत् कर्ता केवलं कर्ता इति रूपं ततः अस्माभिः गतसूत्रं दृष्टं संपरिभ्यां करोतौ भूषणे इति तत्र तेन सूत्रेण किम् अभूत् सुट् आगमः कृतः सुट् आगमकरणानन्तरम् अधुना अस्य सूत्रस्य अत्र कार्यं भवति इदं सूत्रं किं वदति इदं सूत्रं वदति यदि तत्र सम उपसर्गः वर्तते सम उपसर्गात् अनन्तरं यदि तत्र सुट् आगमः अस्ति चेत् तदा समः रु स्यात् इति अर्थः यस्य कृते विहितः तस्य अधुना कृतः सम् र स्कर्ता इति रूपम् अत्र प्रक्रिया न समाप्ता इतोपि सूत्राणि भविष्यन्ति संस्कर्ता इति रूपसाधनार्थम् अग्रिमं सूत्रं प्रति गच्छामः एतावता स्पष्टं यदि प्रश्नाः सन्ति चेत् मां पृच्छन्तु अग्रे सरामि अधुना पृच्छतु So, sir, this sum plus partial ra plus karta, this will follow some, meaning, what will be the step before this for the sut adesh? Before now, that first sutra we need to apply. Which one? There will be now first step is sam upasarga plus karta. That's it.
Then in between that there Oh, is Sut Agama by previous sutra. In this so Lagu Siddhanta, samskarta. hmm, before now Samskarta Rupam we have to make, but how it becomes, for that there are many rules, right? So we are going to see them step by step. But before Okay. that there was not explanation of Sam Paribhyam Karoto Bhushane. So I need to bring from outside of Lagu Siddhanta to explain this step. You might have Got it. asked me how there is a Sakara before Karta Rupam. That's why Got previously I explained that previous sutra, that what Okay. first step. Then now this is next step. Rutvam is next step. Then there should be there are many more steps. Now we will see them step by step. So we are starting with sam plus karta. Then we Ha, did sut agama became sam plus karta, meaning ha, karta. Then now correct. we are doing rutvam, so sam plus ra plus karta. Is that Correct. correct? Correct. Okay, There is thank you. Sut Agama in front of some Upasarga. That's how we are bringing Ra, because it says there Got it. should be Su. Sut. Got So, yeah. So got. we got Thank you so much. Ra. Thank you. सर हे आता हे र आलंय ना मध्ये, तर मग Hmm. आपण त्याचा उच्चार करताना हे र कुठे उच्चार नाही करत ना संस्कृतामध्ये. No, no, that is not ultimate form, right? ओके Ultimate form will be something else. You will see ओके now. ओके ओके Okay, now just Rakara Desha we have done, Refa Desha Athva Rutvam we have done. Now there is next step. Let's see. There are two sutras now. Simultaneously they are coming. अत्र अनुनासिकः पूर्वस्य तु वा इति एकं सूत्रं. वा इति कथनेन एकवारं भवति अनुनासिक आदेशः रकारस्य स्थाने रकारात् प्राक्, तथा अनुनासिकात् परोनुस्वारः इति अपरं सूत्रं. क्रमेण एव अत्र स्थापितं तैः. अष्टाध्यायीक्रमेण अपि अत्र विद्यते. अत्र अनुनासिकः पूर्वस्य तु वा, अस्य कः अर्थः अवगन्तव्यः. अधुना यत्र यत्र ऋकारादेशः भवति, ऋत्वं भवति अथवा रेफादेशः भवति, सर्वेषाम् अर्थः समानः. रेफ इति उच्यते चेत् अपि रकार हलन्तरकार, ऋत्वम् इति उच्यते चेत् अपि हलन्तरकारः अवगन्तव्यः. अधुना यत्र यत्र इदं रु प्रकरणं वर्तते, यत्र यत्र रु इति आगमरूपेण आदेशरूपेण विहितः, तत्र तत्र किं भवति? अत्र रु प्रकरणे रकारस्य, रोः नाम किं? रकारस्य पूर्वस्य अनुनासिकः वा स्यात् इति अर्थः. रकारात् पूर्वः यः कोऽपि स्वरः वर्तते, तस्य स्वरस्य कृते अनुनासिक आदेशः भवति. उदाहरणं किम्? अधुना पश्यामः. तत्र किं तत्र प्रीवियसली देयर शुड बी एनी लेटर, either that would be swara or any consonant. Okay, like for example some र स्कर्ता इति स्थितिः. तत्र रकार रोः पूर्वस्य, रोः पूर्वं किम् अस्ति? मकारः वर्तते. मकार मकारस्य किं भविष्यति? अधुना अनुनासिक आदेशः भवति. अधुना मकारस्य अनुनासिकः कः? बिन्दि तद् आगच्छति. तेन सं र स्कर्ता इति स्थितिः. अनेन सूत्रेण तत्र अनुनासिकः भवति. अधुना अस्मिन् पक्षे किं भवति तत् पश्यामः. अत्र विकल्पेन उक्तं, विकल्पेन नाम एकस्मिन् पक्षे तस्य मकारस्य अनुनासिक आदेशः भवति. यस्मिन् पक्षे अनुनासिक आदेशः न, तत्र किम् उच्यते? अनुनासिकं विहाय रोः पूर्वस्मात् वर्णात्, पूर्वस्मात् वर्णः कः? मकारः. तस्य परः अनुस्वारागमः भवति इति अर्थः. नाम किम्? अधुना एवं स्थितिः. सं र स्कर्ता, सं र स्कर्ता इति स्थितिः. अत्र उदाहरणं नाम रूपसिद्धि जाता वा न, इतोपि अग्रिमं सूत्रं तत्र भवति. एतावत् स्पष्टं. किं किम् अभूत्? यत्र यत्र सम इति वर्तते, तस्य मकारः तस्य एकस्मिन् पक्षे अनुनासिकः भवति. कदा भवति? अस्मिन् रो प्रकरणे भवति. रोः पूर्वः विद्यमानः यः वर्णः, तस्य अनुनासिकः भवति इति अर्थः. अत्रापि तथैव, किन्तु अत्र अनुस्वार आगमः रूपेण भवति. अत्र अनुनासिक आगमरूपेण भवति, अत्र अनुस्वारः भवति. तावदेव भेदः.
अस्तु, तेन किम्? अधुना अग्रे गच्छामः। अग्रिमं सूत्रमस्ति खरवसानयोर्विसर्जनीयः। अतीव महत्वपूर्णं सूत्रं, विसर्जनीय। स्मरणीयं। पुनः पुनः अग्रिमेषु प्रकरणेषु पौनः पुण्येन इदं सूत्रम् आगच्छति, सर्वदा स्मरणीयम्। अधुना अवगच्छन्तु, यत्र कुत्रापि रेफः वर्तते, रकारः वर्तते, तस्य विसर्गः केन भवति चेत् अनेन सूत्रेण। पश्यन्तु, खरि परे सति अवसाने च पदान्तस्य रेफस्य विसर्गः स्यात्। पदान्ते किं भवेत्? पदान्तरेफः भवेत्। उदाहरणं किं? सम् इति वर्तते। तत्र समस्तुटि अनेन, अधुना पुनः प्राक्रमेण अहम् अत्र सर्वाणि सूत्राणि आनयामि। तत्र सकारादेशः भवति समस्तुटि इत्यनेन, तस्य क्षम्यताम्, अत्र मया सम्परिभ्यां करोतौ भूषणे इत्यनेन सुटागमः भवति। अत्र सम्परिभ्यां पुनः एक स्टेप वर्धनीया भवति। अधुना समस्तुटि इत्यनेन वस्तुतः तत्र किं भवति तद् बोधयामि, एकनिमेषम्। सम् तेन स्पर्ता इति स्थितिः जाता। अधुना एतावती स्थितिः पूर्वमेव वर्तते। एतावता प्रीवियस् क्रमेण तत्र सम्परिभ्यां सकार सकार आगतः, तस्य सकारस्य तत्र पूर्वमेव रकारः कृतः, रकारादेशः कृतः, ऋत्वं कृतं बाय समस्तुति। ततः अनन्तरम् अस्माभिः सूत्रद्वयम् अनुनासिकः अनानुनासिक आदेशार्थ आगमार्थम् अस्माभिः सूत्रद्वयं पूर्वमेव दृष्टं। ततः अधुना अस्य सूत्रस्य आवश्यकता। इदं सूत्रं किं वदति? यः खरि पदस्य अन्ते यदि रकारः वर्तते, अत्र रकारः अस्ति, तस्य रकारस्य विसर्गः भवति कदा? यदि तस्य अग्रे यदि खर प्रत्याहारस्थ नाम, if there is a hard consonant in front of rakara, that rakara is going to change into visarga. That's it. So in both parts there will be visarga rakara replaced by visarga, right? So you can understand there was a sum that will stay as it is. Rakara will change into visarga. So sum plus visarga plus karta. कर्ता तत्र तथैव अवशिष्यते। कर्ता इति रूपं लेखनीयं खलु उभयत्र। यान् कालः अवशिष्टः निमेषत्रयम्। अत्रापि सकारः तु न निर्गतः खलु। संस्कृत अस्तु। ततः अनन्तरम् अधुना खर्वसानयोर्विसर्जने इत्यनेन सूत्रेण तत्र विसर्गादेशः कृतः। अधुना विसर्गानन्तरं तत्र वस्तुतः इदं वार्तिककारैः उच्यते। ते वदन्ति सम्पुङ्कानां सो वक्तव्यः इति। यदि सम् उपसर्गसम्बन्धी तत्र किमपि कार्यं वर्तते, पुं संबंधी किमपि कार्यं वर्तते, अथवा कान् इति किं सर्वनाम वर्तते खलु, किं कः कौके कं कौ कान् संबंधी यदि किमपि कार्यं वर्तते चेत् तत्र सः इति वक्तव्यः। वस्तुतः अत्र विसर्गादेशः भवति, किन्तु वार्तिककाराः वदन्ति यदि तत्र सम उपसर्ग संबंधी किमपि कार्य वर्तते, अत्र पुं शब्द नास्ति तथा कान् इति अपि नास्ति, किन्तु सम संबंधी कार्यं वर्तते, तत्र विसर्गः न वक्तव्यः, तत्र साक्षात् सकारः वक्तव्यः। तेन किं भवति? तेन
सम्पुङ्कानां स्ववक्तव्य इत्यनेन वस्तुतः तत्र संस्कारः तथा संस्कारः इति रूपद्वयं सिद्ध्यति। तत्र एकस्य सकारस्य पुनः लोपः भवति, तदस्माभिः न पठितम् इति कृत्वा तस्य अधुना अत्र उल्लेखः मास्तु। तत्र केवलं सकारस्य लोपः भवति इति अवगच्छन्तु। एकस्य सकारस्य लोपः भवति, अवशिष्यते संस्कारः संस्कारः इति। अस्तु, इति रूपद्वयम् अनुना एतैः सूत्रैः साधितं। क्रमः अवगच्छन्तु। प्रथमतया तत्र सम्परिभ्यां करोतु अनेन सुट् आगमः उभयत्र न, सुट् आगम एक एव अत्र लेखनीयं वस्तुतः, यतोहि तत्र समाना एव स्थितिः। सुट् आगमः कृतः, सुट् इति परे विद्यते चेत् तत्र समस्सूटि इत्यनेन किं रकारः आदेशः भवति बाय समस्सूटि। अस्तु, रकारः अस्तु। अधुना ततः अनन्तरम् अत्र अनुनासिकः भवति बाय अनुनासिक अनेन सूत्रेण अत्र अनुनासिकः पूर्वस्य तु वा इत्यनेन अनुनासिक आदेशः। अत्र अस्मिन् पक्षे अनुनासिकः भवति केन? अत्र अनुनासिक एकनिमेषं प्लीस्, किमर्थं भवति? अनेन सूत्रेण अनुनासिकात् परोनुस्वारः, अनेन सूत्रेण अनुस्वारागमः अपि अनुनासिकः अपि भवति। नाम अनुस्वार अत्र लेखनीयम्, अनुस्वारस्य एव अपरं नाम अनुनासिक इति। अस्तु, ततः किं खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण तत्र रकारस्य विसर्गः अभूत्। ततः सम्पुङ्कानां सोवक्तव्यः इति वार्तिकेन तत्र संसम्बन्धी यदि कार्यं वर्तते चेत् तस्य विसर्गः न कर्तव्यः, तत्र साक्षात् सकारः कर्तुं शक्यः इति कृत्वा संस्कारः संस्कारः इति रूपद्वयम् अनेन भवन्ति। Is there another halanta sa is there or We only can one? see, but probably you will see only one sakara. Why? Another sakara gets loop. Okay.